विद्यते भ्रवकुशे तडिदम्बराय गुञ्जावतंस परिपिच्छलसन्मुखाय वन्यस्रजे कवलवेत्रविषाणवेणु रत्नश्री मृदुपदे पशुपाङ्गजाय नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। मान्येभ्यः सर्वेभ्यः विद्वद्वर्येभ्यः मे नमांसि। मम नाम कृष्णचंद्र कवि। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरे पुराण विभागे संविदाध्यापकरूपेण कार्यरतः अस्मि। मम एतस्मिन् प्रसंगे मम अयं विषयः भवति भारतीय ज्ञानपरम्परायां भक्तिदर्शनं। तत्र अस्माकं भारतीयपरम्परायां ज्ञानं सर्वप्राथम्येन स्वीक्रियते। इयम् अस्माकं परम्परा प्राचीनकालात् यदा सृष्टेः आरम्भः अभूत् तद्दिनादेव आरभ्य अस्माकं ज्ञानं परम्परा प्रचलिता अस्ति। अस्यां परम्परायां 14 शास्त्राणि भवन्ति। तानि शास्त्राणि यथा पुराण न्याय मीमांसा धर्मशास्त्रांग मिश्रिता वेदाश्चत्वार निर्भिन्ना धर्मस्यांग 14। अर्थात् पुराण न्याय मीमांसा शास्त्रं धर्मशास्त्रं वेद 4 वेदाः पुनश्च षड्वेदांगानि एवं संभूय 14 शास्त्राणि भवन्ति। एतेषु शास्त्रेषु प्रप्रथमं शास्त्रं भवति पुराणशास्त्रम्। एतत् शास्त्रं भगवता व्यासदेवेन विरचितम्। अत एव उच्यते 18 पुराणानां कर्ता सत्यवती सुतः। पुराणानि भवन्ति 18, परन्तु पुराणानाम् इयं मान्यता वर्तते यत् एतानि पुराणानि प्राचीनकाले एक एव आसन्। तत्र पुराणमेकमेवासीत्। अस्मिन् कल्पान्तरेण त्रिवर्गसाधनं पुण्यं शतकोटिप्रविस्तरम्। अर्थात् पुराणानि प्राचीनकाले यदा ब्रह्मणा स्मृतानि तस्मिन् समये पुराणानि एक एव आसन्। अतः यत्र शतकोटिसंख्यकाः श्लोकाः आसन्। तदनु भगवता व्यासदेवेन यदा कलियुगः समायातः कलियुगीयमानवानाम् अल्पायुः अल्पज्ञानं च वीक्ष्य भगवता व्यासदेवेन शतकोटि विस्तारयुक्तं पुराणशास्त्रं 4 लक्ष श्लोकेषु विभाजितम्। तानि एव तद्विभाजनम् एव 18 पुराणम् इति उच्यते। 18 पुराणानि यथा महद्वयं भद्वयं चैव व्रत्रयं व चतुष्टयम् अनापलिङ्गपुष्कानि पुराणानि प्रचक्ष्यते इति देवीभागवतस्य मतमस्ति। 18 पुराणेषु पुराणानां मुख्यविषयः भवति भक्ति एव। कथम ईश्वरे भक्ति संपादनीया। ईश्वर प्राप्ति यद्यपि अन्यानि दर्शनानि अन्यानि शास्त्राणि विविध उपायान् वर्णयन्ति, तथापि पुराणशास्त्रं केवलं भक्त्या एव ईश्वरस्य दर्शनं भवेत् अथवा ब्रह्म साक्षात्कारः भवेत् इति पुराणानि निर्दिशन्ति। अतः पुराणानि भक्तिपरकाणि शास्त्राणि इति मन्यन्ते। सर्वत्र पुराणेषु भक्तेः एव लक्षणं, भक्तेः उदाहरणं, भक्तेः स्वरूपम् एव निरूपितम् अस्ति। एवं तदनु 18 पुराणेषु श्रीमद्भागवतं महापुराणं सर्वतोधिकं भक्ति ज्ञानप्रदायकं शास्त्रमिति मन्यते। श्रीमद्भागवतस्य बहूनि तथ्यानि स्वीकृत्य भक्तिशास्त्रस्य आचार्याः नैकानि लक्षणानि प्रतिपादयन्ति। अत्र मया अयं विषयः स्वीक्रियते
यद् भक्तिदर्शनं ज्ञानपरम्परा भारतीयज्ञानपरम्परायां भक्तिदर्शनं कथम् आवश्यकं तदेव मया अत्र निरूप्यते। सर्वस्य जीवस्य मृत्युः अवश्यमेव भवति। एकस्मिन् दिने अवश्यमेव मृत्युः भवति। यदि मृत्युः अस्माकं चिरन्तनं भवति तर्हि अस्माभिः सदा मोक्षस्य विषये चिन्ता करणीया। मोक्षं विना जीवः वारं चङ्क्रमते संसारे। अतएव भगवता श्रीकृष्णेन भगवद्गीतायाम् अभिहितं जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि। यस्य मृत्युः भवति तस्य जन्म अवश्यमेव भवति। यस्य जन्मोऽपि जायते सः अवश्यमेव मृत्युं लभते। मृत्युसंसारात् पारगमनार्थं भक्तिशास्त्रम् अनुपम्यं शास्त्रं भक्तिदर्शनम् अतीव अनुपम्यम् इति अभियते। तदनु यदि भक्तेः एतादृशं माहात्म्यं वर्तते तर्हि भक्तिशब्दस्य कः अर्थः? भक्तिशब्दस्य अर्थः यदा इति चिन्तनेन तदा व्याकरणशास्त्रं भक्तिशब्दस्य निरुक्तिम् एवं प्रतिपादयति। भज सेवायाम् इति धातोः तिन् प्रत्यये भक्तिशब्दः निष्पद्यते। अर्थात् भज धातोः अर्थः भवति सेवा पूजा वा। अर्थात् ईश्वरस्य पूजा सेवा एव भक्तिः इति वक्तुं शक्यते। अन्यस्य कस्यापि सेवा पूजा भक्ति भवितुं नार्हति। यथा अस्माभिः पितृसेवा क्रियते, राजसेवा क्रियते, अन्यस्य मातृसेवा क्रियते, परन्तु एषा या सेवा सा भक्तिपदवाच्या न भवेत्। पितृभक्ति भवति, मातृभक्ति भवति, परन्तु या ईश्वरभक्ति सा एव भक्ति इति वक्तुं शक्यते इति शास्त्रकाराणां निश्चयः अस्ति। तदनु आगच्छति भक्तेः लक्षणम्। इयं या भक्तिः अस्माभिः उच्यते तस्याः भक्तेः किं लक्षणं? तदा भक्तिशास्त्रस्य आचार्याः एवं निरूपयन्ति। सा तु परमप्रेमरूपा। देवर्षि नारदेन स्वकीय भक्तिसूत्रे प्रतिपादयति सा तु परमप्रेमरूपा। अर्थात् सा भक्तिः ईश्वरे परमप्रेमरूपा भवेत्। प्रेम नाम श्रद्धा। श्रद्धा कीदृशी? अस्माभिः श्रद्धा तु सर्वत्र क्रियते, परन्तु सा श्रद्धा भवति कामनायुक्ता, हेतुयुक्ता श्रद्धा अस्ति। परन्तु ईश्वरे या अस्माकं श्रद्धा भवति, यदि सा श्रद्धा हेतुरहिता भवेत् सा एव श्रद्धा भक्तिपदवाच्या इति देवर्षि नारदस्य मतमस्ति। पुनश्च शाण्डिल्यः भक्तिदर्शनाचार्येषु शाण्डिल्यः कथयति ईश्वरप्रणिधानात्। पुनश्च सा भक्ति भवति ईश्वरे अत्यधिकप्रेमरूपा भवति। यदि अत्यधिकप्रेम क्रियते ईश्वरे हेतुरहिता भवति चेत् शाण्डिल्यस्य मतानुसारमपि सा भक्तिपदवाच्या भवति। पुनश्च विष्णुपुराणमपि कथयति, भक्तिलक्षणं कथयति अनन्य ममता विष्णु ममता प्रेमसङ्गता भक्तिरित्युच्यते भीष्म प्रह्लादोद्धव नारदैः। अर्थात् यदि अस्माभिः ईश्वरे अनन्य ममता भावेन अनन्य श्रद्धया यदि भक्ति क्रियते, यदि ईश्वरस्य सेवा पूजनादिकं क्रियते, सा एव सेवा भक्तिपदवाच्या भवितुमर्हति। पुनश्च आगच्छति भक्तेः लक्षणं, भक्तेः भेदः। इयं या भक्तिः कथ्यते सा भक्तिः भवति आदौ भक्तिः द्विविधा भवति, पराभक्तिः गौणीभक्तिश्च। या पराभक्तिः इति उच्यते सा सर्वस्मिन् ईश्वरे अनन्यभावः पराभक्तिः इति कथ्यते। यत्र ज्ञानस्य आवश्यकता नास्ति, केवलम् ईश्वरे अनन्यश्रद्धाभावः एव भक्तिः भवति। एतादृशी भक्ति
प्रह्लाद उद्धव नारद पुनश्च हनुमान इत्यादिषु भक्तप्रवरेषु विद्यमाना आसीत्। द्वितीया भक्ति भवति गौणी भक्ति। गौणी भक्ति अपि द्विविधा जायते। तत्र एका भवति वैधी भक्ति, अन्या भवति रागानुगा भक्ति। या वैधी भक्ति उच्यते तस्याः वैधी भक्तेः लक्षणं रूपगोस्वामिना एवं प्रतिपादयति यत् शासनेनैव शास्त्रस्य सा वैधी भक्तिरुच्यते। अर्थात् यत्र ज्ञानस्य आवश्यकता न भवति, केवलं शास्त्राणाम् अध्ययनेन अध्यापनेन अस्माकं यद् ज्ञानम् उत्पद्यते तेन ज्ञानेन अस्माभिः ईश्वरे या श्रद्धाभावः प्रदर्श्यते, सा श्रद्धाभावः एव स एव श्रद्धाभावः भक्तिपदवाच्या भवति। एवं वैदिभक्तेः लक्षणं तत्र रूपगोस्वामिना हरिभक्तिरसामृतसिन्धु कथितमस्ति। पुनश्च रागानुगा एषा वैदिभक्ति नवधा भवति। कदाचित् शास्त्रकाराः वैदिभक्तिं नवधा भक्ति इति प्रतिपादयन्ति। श्रवणं कीर्तनं विष्णु, स्मरणं पादसेवनम्, अर्चनं वन्दनं दास्यं, सख्यम् आत्मनिवेदनम् इति भागवतकारः नवधा भक्तिं प्रतिपादयति। श्रवणं नाम यत्र ईश्वरस्य कथाश्रवणमेव, कीर्तनं नाम ईश्वरस्य नामकीर्तनं, स्मरणं नाम ईश्वरस्य कथा गुणगणानाम् अनुदिनं स्मरणम्। एवं नवधा भक्तेः स्वरूपं श्रीमद्भागवते प्रतिपादितमस्ति। पुनश्च या द्वितीया भक्ति भवति सा द्वितीया अस्ति रागानुगा। रागानुगा भक्ति अपि द्विविधा भवति, कामानुगा, सम्बन्धानुगा। या कामानुगा भक्तिः इति उच्यते सा कामानुगा भक्ति गोपी ब्रजवल्लभीषु सा भक्ति विराजमाना आसीत्। गोप्यः भगवन्तं श्रीकृष्णम् अनुदिनम् अनुक्षणं प्रतिमुहूर्तं स्मरन्त्यः आसन्। तासां गोपीनां मनसि किमपि ज्ञानं नासीत्। ज्ञानं विना एव ताः भगवन्तं चिन्तयन्त्यः आसन्। अतः गोपीनां या भक्ति भवति सा भक्ति कामानुगा। सा तु उच्यते, रामायणे एका कथा वर्तते। कदाचित् दण्डकारण्यवासिनः मुनयः भगवन्तं श्रीरामं पतिरूपेण प्राप्तुम् अभिलाषं कुर्वन्तः ते भगवन्तं प्रार्थितवन्तः, भवान् अस्माकं पतिरूपत्वम् आगच्छन्तु इति। तदा भगवता अभिहितं यत् एतस्मिन् अवतारे भवतां पतित्वं नैव भविष्यामि। अपि च द्वापरयुगे यदा कृष्णावतारः मम भवेत् तदा एव भवतां सर्वेषां पतिरूपत्वम् अहं गमिष्यामि इति। पुनश्च अतः गोपीनां या भक्तिः मनसि आसीत् सा भक्ति कामानुगा भक्ति इति उच्यते। पुनश्च रागानुगा भक्तेः अन्यः कश्चन भेदः वर्तते। सः भेदः भवति सम्बन्धानुगा। सम्बन्धानुगा नाम सांसारिकसम्बन्धेन या भक्तिः अस्माभिः ईश्वरे क्रियते सा भक्तिः सम्बन्धानुगा भक्तिः इति कथ्यते। यथा नन्द यशोदायां पुनश्च देवकी वसुदेवयोः मध्ये या भक्तिः आसीत्, श्रीकृष्णं दृष्ट्वा एते या भक्तिं प्रतिपादयन्ति सा भक्ति सम्बन्धानुगा इति उच्यते। कदाचित् यशोदा पुत्ररूपेण, कदाचित् अन्येपि सर्वेपि भक्तप्रवराः कदाचित् ईश्वरं पुत्ररूपेण, सखारूपेण, बन्धुरूपेण एवं चिन्तयन्ति। अतः एतादृशी या भक्ति सा सम्बन्धानुगा भक्ति इति कथ्यते। एवं भक्तिदर्शने भक्तेः लक्षणं, भक्तेः भेदः,
भक्तेः वैशिष्ट्यमपि अभिहितं। भक्तेः किं महत्त्वं? कलिजुगे भक्तेः महत्त्वम् अधिकं वर्तते। अत्र ज्ञानस्य अथवा कर्मणः किं कोऽपि प्राधान्यता न भवति। अत एव उच्यते, श्रीमद्भागवतकारः कथयति, कृतादि त्रिजुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवलं भक्ति ब्रह्म सायुज्यकारिणी। अर्थात सत्ययुगे कृतादि त्रिजुगे नाम सत्य त्रेता द्वापर युगे बोध वैराग्य ज्ञान वैराग्ययोः प्राधान्यता आसीत्, परन्तु कलिजुगे केवलं भक्ति एव ब्रह्म सायुज्यकारिणी भवति। अतः कलिजुगे भगवद्भक्तेः माहात्म्यम् अधिकं वर्तते। पुनश्च यदि कलिजुगीयाः मानवाः अल्पायुषः भवन्ति, अल्पज्ञानयुक्ताः सन्ति, अतः एतेषां मुक्तिः कथमपि ज्ञानेन अथवा योगादि साधनेन भवितुं नार्हति। एतद् विचार्य भगवता व्यासदेवेन भक्तेः अभिवर्धनाय विविधानि पुराणानि रचितानि। अतः श्रीमद्भागवतस्य माहात्म्ये अपि एतत् पद्यम् उल्लिखितं वर्तते। त्वया हुतस्तु भगवान् जाति नीचगृहेष्वपि। अर्थात् यदि कश्चन जनः भक्त्या भगवन्तम् ईश्वरम् आहूयति, तेन सन्तुष्टः ईश्वरः अपि नीचगृहेषु अपि गच्छति। यथा माता शबर्याः किमपि ज्ञानं नासीत्, कर्मयोगः अपि तादृशः नासीत्, तथापि तस्य भक्त्या तस्याः मातुः शबर्याः भक्त्या समाकर्षितः भगवान् श्रीरामः तस्याः आश्रमं प्रति जगाम। एवं बहूनि उदाहरणानि उपलभ्यन्ते, यस्मान् प्रतीयते यत् ईश्वरः भक्त्या समाकृष्टः नीचगृहेषु नीचजात्यामपि गच्छति इति। एवं भक्तिदर्शनम् अस्माकं कृते अवधेयम्, अवश्यमेव तस्य जिज्ञासा अस्माभिः करणीया इति उक्त्वा विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्।